चरकसंहिता विमानस्थानं सप्तमोऽध्यायः व्याधितरूपीयविमानम्। अथातो व्याधितरूपीयं विमानं व्याख्यास्यामः इति स्माह भगवानात्रेयः। इह खलु द्वौ पुरुषौ व्याधितरूपौ भवतः, गुरुव्याधितः लघुव्याधितश्च। तत्र गुरुव्याधित एकः सत्त्वबलशरीरसम्पदुपेतत्वाल्लघुव्याधित इव दृश्यते। लघुव्याधितोऽपरः सत्त्वादीनामधमत्वात् गुरुव्याधित इव दृश्यते। तयोरकुशलाः केवलैचक्षुषैव रूपं दृष्ट्वा अध्यवस्यन्तो व्याधिगुरुलाघवे विप्रतिपद्यन्ते। न हि ज्ञानावयवेन कृत्स्ने ज्ञेये विज्ञानमुत्पद्यते। विप्रतिपन्नास्तु खलु रोगज्ञाने उपक्रमयुक्तिज्ञाने चापि विप्रतिपद्यन्ते। ते यदा गुरुव्याधितं लघुव्याधितरूपमासादयन्ति तदा तमल्पदोषं मत्वा संशोधनकाले अस्मै मृदुसंशोधनं प्रयच्छन्तो भूय एवास्य दोषानुदीरयन्ति। यदा तु लघुव्याधितं गुरुव्याधितरूपमासादयन्ति तदा तं महादोषं मत्वा संशोधनकाले अस्मै तीक्ष्णं संशोधनं प्रयच्छन्तो दोषानतिनिर्हृत्य शरीरमस्य क्षिण्वन्ति। एवमवयवेन ज्ञानस्य कृत्स्ने ज्ञेये ज्ञानमभिमन्यमानाः परिस्खलन्ति। विदितवेदितव्यास्तु भिषजः सर्वं सर्वथा यथासम्भवं परीक्ष्यं परीक्षाध्यवस्यन्तो न क्वचिदपि विप्रतिपद्यन्ते यथेष्टमर्थमभिनिर्वर्तयन्ति चेति। भवन्ति चात्र सत्त्वादीनां विकल्पेन व्याधिरूपमथातुरे दृष्ट्वा विप्रतिपद्यन्ते बाला व्याधिबलाबले। ते भेषजमयोगेन कुर्वन्त्यज्ञानमोहिताः व्याधितानां विनाशाय क्लेशाय महतेऽपि वा। प्राज्ञास्तु सर्वमाज्ञाय परीक्ष्यमिह सर्वथा न स्खलन्ति प्रयोगेषु भेषजानां कदाचन। इति व्याधितरूपाधिकारे व्याधितरूपसंख्याग्रसम्भवं व्याधितरूपहेतुविप्रतिपत्तौ कारणं सापवादं सम्प्रतिपत्तिकारणैचानपवादन्निशम्य भगवन्तमात्रेयमग्निवेशोतः परं सर्वक्रिमीणां पुरीशसंश्रयाणां समुत्थानस्थानसंस्थानवर्णनामप्रभावचिकित्सितविशेषान् पप्रच्छोपसंगृह्य पादौ। अथास्मै प्रोवाच भगवानात्रेयः इह खलु अग्निवेश विंशतिविधाः कृमयः पूर्वमुद्दिष्टा नानाविधेन प्रविभागेन अन्यत्र सहजेभ्यः ते पुनः प्रकृतिभिर्विभज्यमानाश्चतुर्विधा भवन्ति। तद्यथा पुरीषजाः श्लेष्मजाः शोणितजा मलजाश्चेति। तत्र मलो बाह्यश्चाभ्यन्तरश्च। तत्र बाह्यमलजातान् मलजान् संचक्ष्महे। तेषां समुत्थानं मृजावर्जनं स्थानं केशश्मश्रुलोमपक्ष्मवासांसि संस्थानम् अणवस्तिलाकृतयो बहुपादाश्च वर्णः कृष्णः शुक्लश्च नामानि यूकाः पिपीलिकाश्च प्रभावः कण्डूजननं कोठपीडकाभिनिर्वर्तनै च चिकित्सितन्तु खलु येषामपकर्षणं मलोपघातः मलकराणाय च भावानामनुपसेवनमिति। शोणितजानान्तु खलु कुष्ठैः समानं समुत्थानं स्थानं रक्तवाहिन्यो धमन्यः संस्थानम् अणवो वृत्ताश्चापादाश्च सूक्ष्मत्वाच्चैके भवन्ति अदृश्याः। वर्णः ताम्रः नामानि केशादा लोमादा लोमद्वीपाः सौरसा औडुम्बरा जन्तुमातरश्चेति। प्रभावः केशश्मश्रुनखलोमपक्ष्मापध्वंसः व्रणगतानाय च हर्षकण्डुतोदसंसर्पणानि अतिवृद्धानाय च त्वक्शिरास्नायुमांसतरुणास्थिभक्षणमिति। चिकित्सितमपि येषां कुष्ठैः समानं
तदुत्तरकालमुपदेक्ष्यामः। श्लेष्मजाः क्षीरगुडतिलमत्स्यानूपमांसपिष्टान्न परमान्न कुसुम्भस्नेहाजीर्ण पूतिक्लिन्न संकीर्ण विरुद्धासात्म्यभोजनसमुत्थानाः तेषामामाशयः स्थानं ते प्रवर्धमानास्तूर्ध्वमधो वा विसर्पन्ति उभयतो वा। संस्थानवर्णविशेषास्तु श्वेताः पृथुब्रध्नसंस्थानाः केचिद्वृत्तपरिणाः गण्डूपदाकृतयः श्वेतास्ताम्रावभासाश्च केचिदणवो दीर्घास्तन्त्वाकृतयः श्वेताः तेषां त्रिविधानां श्लेष्मनिमित्तानां कृमीणां नामानि अन्त्रादाः उदरादाः हृदयचराः चुरवः दर्भपुष्पाः सौगन्धिकाः महागुदाश्चेति। प्रभावोर्हल्लासः आस्य संस्रवणम् अरोचकाविपाकौ ज्वरः मूर्च्छा जृम्भाक्षवथुः आनाहः अङ्गमर्दः छर्दिः कार्श्यं पारुष्यै चेति। पुरीषजास्तुल्यसमुत्थानाः श्लेष्मजैः तेषां स्थानं पक्वाशयः ते प्रवर्धमानास्त्वधो विसर्पन्ति। यस्य पुनरामाशयाभिमुखाः स्युर्यदन्तरं तदन्तरं तस्योद्गारनिःश्वासाः पुरीषगन्धिनः स्युः। संस्थानवर्णविशेषास्तु सूक्ष्मवृत्तपरिणाहाः श्वेता दीर्घा ऊर्णांशुसङ्काशाः केचित् पुनः स्थूलवृत्तपरिणाहाः श्यावनीलहरितपीताः तेषां नामानि ककेरुकाः मकेरुकाः लेलिहाः सशूलकाः सौसुरादाश्चेति। प्रभावः पुरीषभेदः कार्श्यं पारुष्यं लोमहर्षाभिनिर्वर्तनै च। त एव चास्य गुदमुखं परितुदन्तः कण्डूञ् चोपजनयन्तो गुदमुखं पर्यासते। त एव जातहर्षा गुदनिष्क्रमणमतिवेलं कुर्वन्ति इत्येष श्लेष्मजानां पुरीषजानां च कृमीणां समुत्थानादिविशेषः। चिकित्सितं तु खल्वेषां समासेनोपदिश्य पश्चाद्विस्तरेणोपदेक्ष्यामः। तत्र सर्वकृमीणामपकर्षणमेवादितः कार्यं ततः प्रकृतिविघातः अनन्तरं निदानोक्तानां भावानामनुपसेवनमिति। तत्रापकर्षणं हस्तेनाभिगृह्य विमृश्योपकरणवता अपनयनमनुपकरणेन वा स्थानगतानां तु कृमीणां भेषजेनापकर्षणं न्यायतः तच्चतुर्विधं तद्यथा शिरोविरेचनं वमनं विरेचनम् आस्थापनै च इति अपकर्षणविधिः। प्रकृतिविघातस्तेषां कटुतिक्तकषायक्षारोष्णानां द्रव्याणाम् उपयोगः यच्चान्यदपि किञ्चित् श्लेष्मपुरीषप्रत्यनीकभूतं तत् स्यात् इति प्रकृतिविघातः। अनन्तरं निदानोक्तानां भावानामनुपसेवनं यदुक्तं निदानविधौ तस्य विवर्जनं तथा प्रायाणाय चापरेषां द्रव्याणाम् इति लक्षणतश्चिकित्सितमनुव्याख्यातम्। एतदेव पुनर्विस्तरेणोपदेक्ष्यते। अथैनं कृमिकोष्ठमातुरमग्रे षड्रात्रं सप्तरात्रं वा स्नेहस्वेदाभ्यामुपपाद्य श्वोभूते एनं संशोधनं पाययितास्मीति क्षीरगुडदधितिलमत्स्यानूपमांसपिष्टान्न परमान्नकुसुम्भस्नेहसम्प्रयुक्तैर्भोज्यैः सायं प्रातश्चोपपादयेत्। समुदीरणार्थं कृमीणां कोष्ठाभिसरणार्थं च विषक्। अथ व्युष्टायां रात्र्यां सुखोषितं सुप्रजीर्णभक्तैः च विज्ञाय आस्थापनवमनविरेचनैस्तदहरेवोपपादयेद्। उपपादनीयश्चेत् स्यात् सर्वान् परीक्ष्य विशेषान् परीक्ष्य सम्यक्। अथाहरेति ब्रूयात्। मूलकसर्षप लशुनकरैञ्ज शिग्रु मधुशिग्रु खरपुष्पा भूस्तृण सुमुख सुरस कुठेरक गण्डीर कालमालक पर्णासक क्षवक फणिज्झकानि सर्वाण्यथवा यथा लाभं तान्याहृतान्यभिसमीक्ष्य
खण्डशश्छेदयित्वा प्रक्षाल्य पानीयेन सुप्रक्षालितायां स्थाल्यां समावाप्य गोमूत्रेणार्धोदकेनाभिषिच्य साधयेत् सततमवघट्टयन् दर्व्या तमुपयुक्तभूयिष्ठेऽम्भसि गतरसेष्वौषधेषु स्थालीमवतार्य सुपरिपूतं कषायं सुखोष्णं मदनफलपिप्पलीविडङ्गकल्कतैलोपहितं स्वर्जिकालवणितमभ्यासिच्य बस्तौ विधिवदास्थापयेदेनं तथार्कालर्ककुटजाढकीकुष्ठकैडर्यकषायेण वा तथा शिग्रुपीलुकुस्तुम्बुरुकटुकासर्षपकषायेण तथामलकशृङ्गवेर दारुहरिद्रापिचुमर्दकषायेण मदनफलादिसंयोगसम्पादितेन त्रिवारं सप्तरात्रं वा स्थापयेत्। प्रत्यागते च पश्चिमे बस्तौ प्रत्याश्वस्तं तदहरेवोभयतो भागहरं संशोधनं पाययेद्युक्त्या तस्य विधिरुपदेक्ष्यते। मदनफलपिप्पलीकषायस्यार्धाञ्जलिमात्रेण त्रिवृत्कल्काक्षमात्रमालोड्य पातुमस्मै प्रयच्छेत्। तदस्य दोषमुभयतो निर्हरति साधु। एवमेव कल्पोक्तानि वमनविरेचनानि प्रतिसंसृज्य पाययेदेनं बुद्ध्या सर्वविशेषानवेक्षमाणोऽभिषक्। अथैनं सम्यग्विरिक्तं विज्ञायापराह्णे शैखरिककषायेण सुखोष्णेन परिषेचयेत्। तेनैव च कषायेण बाह्याभ्यन्तरान् सर्वोदकार्थान् कारयेच्छश्वत्। तदभावे कटुतिक्तकषायाणाम् औषधानां क्वाथैर्मूत्रक्षारैर्वा परिषेचयेत्। परिषिक्तै चैनं निवातमागारमनुप्रवेश्य पिप्पलीमूलचौव्यचित्रकशृङ्गवेरसिद्धेन यवाग्वादिना क्रमेणोपाचरेत्। विलेपीक्रमागतै चैनमनुवासयेद्विडङ्गतैलेनैकान्तरं द्विस्त्रिर्वा। यदि पुनरस्यातिप्रवृद्धान् शीर्षादान् कृमीन् मन्येत शिरस्यैवाभिसर्पतः कदाचित् ततः स्नेहस्वेदाभ्यामस्य शिर उपपाद्य विरेचयेदपामार्गतण्डुलादिना शिरोविरेचनेन। यस्त्वभ्यवहार्यविधिः प्रकृतिविघातायोक्तः कृमीणामथ तमनुव्याख्यास्यामः। मूलकपर्णीं समूलाग्रप्रतानामाहृत्य खण्डशश्छेदयित्वा उलूखले क्षोदयित्वा पाणिभ्यां पीडयित्वा रसं गृह्णीयात्। तेन रसेन लोहितशालितण्डुलपिष्टं समालोड्य पूपलिकां कृत्वा विधूमेष्वङ्गारेषूपकुड्य विडङ्गतैललवणोपहितां कृमिकोष्ठाय भक्षयितुं प्रयच्छेत्। अनन्तरं चाम्लकाञ्जिकमुदश्विद्वा पिप्पल्यादिपञ्चवर्गसंसृष्टं सलवणमनुपाययेत्। अनेन कल्पेन मार्कवार्कसहचरनीपनिर्गुण्डी सुमुखसुरसकुठेरकगण्डीर कालमालकपर्णासक्षवकफणिज्झक बकुलकुटजसुवर्णक्षीरी स्वरसानामन्यतमस्मिन् कारयेत् पूपलिकाः। तथा किणिः किराततिक्तकसुवहामलक हरितकी बिभीतकस्वरसेषु कारयेत् पूपलिकाः। स्वरसांश्चैतेषामेकैकशो द्वन्द्वशः सर्वशो वा मधुविलुलितान् प्रातरनन्नाय पातुं प्रयच्छेत्। अथाश्वशकृदाहृत्य महति किलिञ्जके प्रस्तीर्य आतपे शोषयित्वा उदूखले क्षोदयित्वा दृषदि पुनः सूक्ष्मचूर्णानि कारयित्वा विडङ्गकषायेण त्रिफलाकषायेण वाष्टकृत्वो दशकृत्वो वातपे सुपरिभावितानि भावयित्वा दृषदि पुनः सूक्ष्माणि चूर्णानि कारयित्वा नवे कलशे समावाप्यानुगुप्तं निधापयेत्। तेषां तु खलु चूर्णानां पाणितलं यावद्वा साधु मन्येत तत् क्षौद्रेण
संसृज्य कृमिकोष्ठिने लेढुं प्रयच्छेत्। तथा भल्लातकास्थीनाहृत्य कलशप्रमाणेन चापोथ्य स्नेहभाविते दृढे कलशे सूक्ष्मानेकच्छिद्रब्रध्ने शरीरमुपवेष्ट्य मृदावलिप्ते समावाप्योडुपेन पिधाय भूमा वाकण्ठन्निखातस्य स्नेहभावितस्यैवान्यस्य दृढस्य कुम्भस्योपरि समारोप्य समन्ताद् गोमयैरुपचित्य दाहयेत्। स यदा जानीयात् साधुदग्धानि गोमयानि विगतस्नेहानि च भल्लातकास्थीनीति ततस्तं कुम्भमुद्धरेत्। अथ तस्माद्द्वितीयात् कुम्भात् स्नेहमादाय विडङ्गतण्डुलचूर्णैः स्नेहार्धमात्रैः प्रतिसंसृज्यातपे सर्वमहः स्थापयित्वा ततोऽस्मै मात्रां प्रयच्छेत् पानाय। तेन साधु विरिच्यते। विरिक्तस्य चानुपूर्वी यथोक्ता। एवमेव भद्रदारुसरलकाष्ठस्नेहानुपकल्प्य पातुं प्रयच्छेत्। अनुवासयेच्चैनमनुवासनकाले। अथाहरेति ब्रूयात्। शारदान् नवान् स्थिलान् सम्पदुपेतान् तानाहृत्य सुनिष्पूतान् निष्पूय सुशुद्धान् शोधयित्वा विडङ्गकषाये सुखोष्णे प्रक्षिप्य निर्वापयेदादोषगमनात्। गतदोषानभिसमीक्ष्य सुप्रलूनान् प्रलुञ्च्य पुनरेव सुनिष्पूतान् निष्पूय सुशुद्धान् शोधयित्वा विडङ्गकषायेण 3 सप्तकृत्वः सुपरिभावितान् भावयित्वा आतपे शोषयित्वा उलूखले संक्षुद्य दृशदि पुनः श्लक्ष्णपिष्टान् कारयित्वा द्रोण्यामभ्यवधाय विडङ्गकषायेण मुहुर्मुहुरवसिञ्चन् पाणिमर्दमेव मर्दयेत्। तस्मिंस्तु खलु प्रपीड्यमाने यत्तैलमुदीयात् तत्पाणिभ्यां पर्यादाय शुचौ दृढे कलशे न्यस्यानुगुप्तन्निधापयेत्। अथाहरेति ब्रूयात्। तिल्वकोद्दालकयोर्द्वौ बिल्वमात्रौ पिण्डौ श्लक्ष्णपिष्टौ विडङ्गकषायेण तदर्धमात्रौ श्यामात्रिवृतयोः अतोर्धमात्रौ दन्तीद्रवन्त्योः अतोर्धमात्रौ च चव्यचित्रकयोरिति। एतं संभारं विडङ्गकषायस्य अर्धाढकमात्रेण प्रतिसंसृज्य तत्तैलप्रस्थं समावाप्य सर्वमालोड्य महति पर्योगे समासिच्चाग्नावधिश्रित्यासने सुखोपविष्टः सर्वतः स्नेहमवलोकयन्नजस्रं मृद्वग्निना साधयेद्दर्व्या सततमवघट्टयन्। स यदा जानीयाद्विरमति शब्दः प्रशाम्यति च फेनः प्रसादमापद्यते स्नेहः यथास्मै च गन्धवर्णरसोत्पत्तिः संवर्तते च भैषज्यमङ्गुलिभ्यां मृद्यमानमनतिमृद्वनतिदारुणमनङ्गुलिग्राहि चेति स कालस्तस्यावतारणाय। ततस्तमवतार्य शीतीभूतमहतेन वाससा परिपूय शुचौ दृढे कलशे समासिच्य पिधानेन पिधाय शुक्लेन वस्त्रपट्टेनावच्छाद्य सूत्रेण सुबद्धं सुनिगुप्तन्निधापयेत्। ततोऽस्मै मात्रां प्रयच्छेत् पानाय। तेन साधु विरिच्यते। सम्यगपहृतदोषस्य चानुपूर्वी यथोक्ता। ततश्चैनमनुवासयेदनुवासनकाले। एतेनैव च पाकविधिना सर्षपातसी करैजकोशातकी स्नेहानुपकल्प्य पाययेत् सर्वविशेषानवेक्षमाणः तेनागदो भवति। एवं द्वयानां श्लेष्मपुरीषसम्भवानां कृमीणां समुत्थानसंस्थानवर्णनामप्रभावचिकित्सितविशेषा व्याख्याताः सामान्यतः। विशेषतस्तु स्वल्पमात्रमास्थापनानुवासनानुलोमहरणभूयिष्ठन्
तेष्वेवौषधेषु पुरीषजानां कृमीणाय चिकित्सितं कर्तव्यं। मात्राधिकं पुनः शिरोविरेचनवमनोपशमनभूयिष्ठं तेष्वेवौषधेषु श्लेष्मजानां कृमीणाय चिकित्सितं कार्यम् इत्येष कृमिघ्नो भेषजविधिरनुव्याख्यातो भवति। तमनुतिष्ठता यथा स्वं हेतुवर्जने प्रयतितव्यम्। यथोद्देशमेवमिदं कृमिकोष्ठचिकित्सितं यथावदनुव्याख्यातं भवति। भवन्ति चात्र अपकर्षणमेवादौ कृमीणां भेषजं स्मृतं, ततो विघातः प्रकृतेर्निदानस्य च वर्जनम्। अयमेव विकाराणां सर्वेषामपि निग्रहे विधिर्दृष्टस्त्रिधा योऽयं कृमीनुद्दिश्य कीर्तितः। संशोधनं संशमनं निदानस्य च वर्जनम् एतावद्भिषजाकार्यं रोगे रोगे यथाविधि। तत्र श्लोकौ व्याधितौ पुरुषौ ज्ञाज्ञौ भिषजौ सप्रयोजनौ 20 कृमयस्तेषां हेत्वादिः सप्तको गणः। उक्तो व्याधितरूपी ये विमाने परमर्षिणा शिष्यसम्बोधनार्थाय व्याधिप्रशमनाय च इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते विमानस्थाने व्याधितरूपीयविमानं नाम 7मोऽध्यायः।